नौमीड्यते भ्रवपुषे तडिदम्बराय गुञ्जावतंस परिपिक्षलसन्मुखाय वन्यस्रजे कवलवेत्र विषाडवेणु लक्ष्मश्रिये मृदुपदे पशुपाङ्गजाय नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। संस्कृत संस्कार शिक्षा समिति द्वारा प्रायोजितायां व्याख्यान श्रृंखलायां भगवत भक्तिम् अवलम्ब्य फेसबुक लाइव मध्ये व्याख्यानस्य अवसरं मह्यम् अद्य सम्प्राप्तः। अत्र मत्कृते अवसरं प्रकल्पितवद्भ्यः अस्यायाः व्याख्यानमालायाः संयोजकेभ्यः प्रोफेसर नीलाभतिवारी वरेभ्यः महाशयेभ्यः सादरं स्वकीयां प्रणतिं निवेदयामि। अन्ये ये संस्कृत अनुरागिणः विद्वांसः सन्ति तेषां समेषां प्रति प्रमाणाञ्जलिं निवेद्य भगवद्भक्तिम् अवलम्ब्य यत्किञ्चित् गुरुचरणैः सम्प्राप्तं तद्भवतां समेषां पुरस्तात् प्रस्तोतुम् इच्छामि। भवति तावत् भक्तिः भगवतः भक्तिः भगवद्भक्तिः भज सेवायां धातोः कितिन् प्रत्ययकरणेन भक्तिः शब्दः निष्पद्यते यस्यार्थः भवति उपासना अनुरक्तिः सेवा च। वस्तुतः अस्माकं भारतीया संस्कृतिः वेदेभ्यः समारभ्यते। वेदेषु काण्डत्रयं भवति। तेषु काण्डत्रयेषु उपासनाकाण्डं भक्तिकाण्डं या भक्तिकाण्डं कथ्यते। भक्तिकाण्डरूपेण स्वीकृतं भवति। वस्तुतः वेदेषु यत् प्रतिपादितं भगवता तत्सर्वं पुराणादिषु व्यासरूपेण कृतं भगवता वेदव्यासेन। वेदानां भाषा दुरूहा कठिना क्लिष्टा प्रतीकमयी च वर्तते। तत्र साधारणजनाः कदाचित् तस्य वेदार्थस्य ग्रहणं कर्तुं न शक्नुवन्ति। तदर्थं भगवता वेदव्यासेन इतिहासपुराणाभ्यां वेदं समुब्रह्मयेत् वेद प्रतिपादितस्य वेदार्थस्य उपबृंहणं कृतं। तर्हि अस्माकम् अत्र विषयः विद्यते भगवद्भक्तिः। भगवान् श्रीकृष्णः श्रीमद्भागवत महापुराणे पुराणस्य 11 स्कन्धे उद्धवम् उद्बोधयन् त्रयाणां मार्गाणाम् उपदेशः दत्तः। वस्तुतः वेद में जो प्रतिपादित तथ्य हैं उन तथ्यों से अवगत कराने के लिए पुराण शास्त्रों का प्रयाण हुआ। पुराण शास्त्र में श्रीमद्भागवत महापुराण भक्ति शास्त्र के रूप में प्रसिद्ध है। विद्यावतां भागवते परीक्षा इति कथनेन सर्वाणि शास्त्राणि श्रीमद्भागवत महापुराणे प्रतिपादितानि वर्तमानानि सन्ति।
परंतु तद् भक्तिशास्त्र रूपेण तस्य प्रसिद्धि अधिका वर्तते। तर्हि भगवान श्रीकृष्णः मनुष्याणां कल्याणार्थं त्रयाणां मार्गाणां निर्देशः दत्तः भक्त प्रवरम उद्धवम। भगवान श्री कृष्ण ने भक्त प्रवर उद्धव को 3 मार्गों का उपदेश दिया कि मनुष्यों के कल्याण के लिए 3 मार्ग हैं। उन तीनों मार्गों में जो भक्ति मार्ग है वह सर्वश्रेष्ठ मार्ग है। योगास्त्रयो मया प्रोक्ता नृणाम श्रेयो विधिस्तया ज्ञानम कर्म च भक्तिश्च नोपायो अन्योस्ति कुत्रचित्। तत्र निर्वीणानां ज्ञानयोगो न्यासिनामिह कर्मसु तेष्वनिर्वीण्यचित्तानां कर्मयोगस्तु कामिनां जदृक्षया मत्कथादौ जातश्रद्धस्तु यः पुमान् न निर्वीणो नातिशक्तो भक्ति योगोस्य सिद्धिदः। वस्तुतः भगवान श्री कृष्ण उद्धव को उपदेश देते हुए कहते हैं कि मनुष्यों के कल्याणार्थ मेरे द्वारा 3 मार्गों का ही उपदेश किया गया है। इस संसार में यही 3 मार्ग हैं। इन तीनों मार्गों के अतिरिक्त कोई अन्य मार्ग नहीं है। जो ज्ञान मार्ग, कर्म मार्ग, भक्ति मार्ग च, इसी को ज्ञान योग, कर्म योग, भक्ति योग के रूप में भी जाना जाता है। तो किसका अधिकार ज्ञान योग में है, किसका अधिकार कर्म योग में है और किसका अधिकार भक्ति योग में है, इसके लिए भी परिभाषा देते हुए भगवान श्री कृष्ण कहते हैं कि निर्वीणानाम ज्ञान योगः। जो लोग संसार से विरक्त हैं, सांसारिक भोगों में जिनकी आसक्ति नहीं है, उनके लिए ज्ञान योग का मार्ग है। उनके लिए ही स्वीकरणीय ज्ञान योग है। जिनको कर्मों में किसी प्रकार की, भोगों में, सांसारिक भोगों में किसी प्रकार की आसक्ति नहीं है, उनके लिए ज्ञान मार्ग का उपदेश दिया है। और तेषु कर्मसु सांसारिक भोगेषु तेष्व अनिर्वीर्ण चित्तानां कर्मयोगस्तु कामिनां। तेषु सांसारिक भोगेषु सांसारिक कर्मसु जे अनिर्वीर्ण चित्ताः सन्ति, जिनकी आसक्ति अभी गई नहीं है, उनके लिए कर्मयोग है। कर्मयोग भी सकाम कर्मयोग, निष्काम कर्मयोग, द्विविध भेद हैं उसके। परंतु जिनकी स्वेच्छा से भगवान की कथाओं में श्रद्धा हो जाए, जिस पुरुष की जदृक्षया मत्कथादौ जात श्रद्धस्तु यः पुमान् न अधिकः विरक्तः न अधिकः आसक्तः तस्य पुरुषस्य कृते, तस्य मनुष्यस्य कृते भक्ति योगः सिद्धिदः भवति। एवमेव प्रकारेण ये 3 मार्गाः सन्ति, तेषु 3 मार्गेषु विरक्तानां कृते ज्ञानयोगः, आसक्तानां कृते कर्मयोगः, तथा च भगवत कथादिषु श्रद्धायुक्तानां कृते भक्ति योगः मार्गः कथितः। वस्तुतः भक्ति योग मार्गः सर्वश्रेष्ठः मार्गः अस्ति। अस्मिन् मार्गे सर्वे गन्तुं शक्नुवन्ति। तत्र तर्हि भक्ति मार्गस्य भूमिकाः काः? तो भक्ति मार्गस्य भूमिका विषये, भक्ति मार्गे कथम आसक्ति भविष्यति, एतदर्थं मधुसूदन सरस्वती महोदयः भक्ति रसायनं नाम ग्रंथं प्रणीतवान्। तस्मिन् ग्रंथे सः भक्ति भूमिकां प्रतिपादयति। तत्र सः कथयति
प्रथमं महतां सेवा तद्दया पात्रतां ततः। वस्तुतः यः भक्ति मार्गे गन्तुम् इच्छति सः सर्वप्रथमं महतां महात्मनां सज्जनानां सेवां कुर्यात्, तेषां शरणे गच्छेत्। यदि सः तत्र गत्वा तेषां शरणे गत्वा सेवां करिष्यति, तेषां शरणं गृहीष्यति, तर्हि तेषां महात्मनानाम् अकारणकरुणानां महात्मनां दयापात्रं भविष्यति। तो प्रथमा या भक्ति भूमिका सा महत् सेवा, द्वितीया भक्ति भूमिका या भवति सा तस्य दयापात्रता, श्रद्धा, तदनन्तरं तेषां महात्मनां धर्मेषु श्रद्धा, एषा तृतीया भूमिका भवति। यदा तेषां महात्मनानां भगवत कथादि ये धर्माः सन्ति तेषु धर्मेषु तस्य श्रद्धा भवति चेत् तदा एव सः साधकः भक्ति मार्गे समागतः साधकः हरिगुणानां श्रवणं कर्तुं शक्नोति। तर्हि हरिगुणश्रुतिः तस्य कृते, हरिगुणानां श्रुतिः तस्य कृते भवति, जायते। अतएव एषा हरिगुणश्रुति चतुर्थी भक्ति भूमिका भवति। यदा हरिगुणस्य श्रवणं भवति तदा तस्मिन् भक्ते या भक्ति मार्ग विद्यमाने तस्मिन् साधके रत्यंकुरस्य उत्पत्तिः भवति। रतेः अंकुरः उत्पद्यते। यदा रत्यंकुरः उत्पद्यते तदा सः अधिकः तत्र आसक्तः भवति, तस्मिन् मार्गे इतोपि दृढतया अवस्थातुम् इच्छति। तर्हि स्वरूपाधिगतिः भवति, भगवतः स्वरूपस्य अधिगमनं भवति। एषा भवति षष्ठी भक्ति भूमिका, प्रेम वृद्धिः परानन्दे। तदनन्तरं यदा स्वरूपाधिगतिः भवति तदनन्तरं तस्मिन् परानन्दे प्रेम वृद्धिः भवति। प्रेम वृद्धिः भवति परानन्दे, एषा भवति सप्तमी भक्ति भूमिका। तदनन्तरं तस्य परमेश्वरस्य आत्मतत्त्वस्य ईश्वरस्य हृदि स्फुरणं जायते, एषा अष्टमी भक्ति भूमिका। और भगवत धर्मनिष्ठातः स्वस्मिन् तद्गुणशालिता अनन्तरं भगवत धर्मनिष्ठः स भक्तः स्वस्मिन् स्व आत्मनि भगवत गुणानां अनुभवं करोति और तत्र प्रेमणः परमा काष्ठा जायते। एषा एव भक्ति, एताः सर्वाः भक्ति भूमिकाः कथिताः। तर्हि भक्ति मार्गे यः कोऽपि गच्छति तर्हि सर्वप्रथमं सः महात्मनां सज्जनानां भगवद्भक्तानां सत्संगं कुर्यात्। यदि सत्संगं करोति चेत् तर्हि तेन अवश्यमेव तस्य हृदि भगवत गुणानां प्रकटनं भवति, सः भक्ति मार्गे प्रचलति। तुलयामि लवेनापि भागवते कथितम्, अतएव अस्मिन् विषये भागवते कथितं कि तुलयामि लवेनापि न स्वर्गं न पुनर्भवं भगवत संगी संगस्य मर्त्यानां किमुताशिषः। अर्थात तुलयामि लवेनापि न स्वर्गं न पुनर्भवं, स्वर्गम अपुनर्भवं मोक्षमपि सत्संगस्य लवेनापि तोलयितुं न शक्यते। तर्हि मर्त्यानाम् आशिषः अर्थात संसारे जायमानाः भोगाः सत्संगेन कथं तोलितुं शक्ताः भविष्यन्ति। अर्थात कहने का अभिप्राय है कि सत्संग ही प्रधान है, सत्संग के द्वारा ही भक्ति मार्ग पर चला जा सकता है। सत्य और उस सत्संग के एक लव मात्र सुख का भी, उस लव मात्र सुख को भी
स्वर्ग से और मोक्ष से तुलना नहीं की जा सकती है, तो संसार में प्राप्त किए जाने वाले भगवत भोगों से कैसे उसकी तुलना हो सकती है। महत्सेवां द्वार भागवते ऋषभदेव स्वपुत्रान् संबोधयन् कथयति महत्सेवा द्वार माहुर विमुक्ते है तमो द्वारम योषिताम संगी संगम। अर्थात कि महत्सेवा महत्संगः महात्मनाम संगः सज्जनानाम संगः सत्संगः विमुक्ते है द्वारम इति। विमुक्ति का द्वार यदि कुछ है तो महात्माओं की सेवा, सज्जनों की सेवा, भगवत भक्तों की सेवा। तमो द्वारम योषिताम संगी संगम नाना व्यसनेषु संगानाम स्त्री लंपटानाम संगम तमो द्वारम भवति इति भगवान भगवतावतारः भगवान ऋषभदेव स्वपुत्रान् तत्र उद्बोधयति। एवं प्रकारेण अत्र या प्रथमा भक्ति भूमिका तस्य उपरि तत्तु सत्संगस्य माहात्म्यं प्रतिपादयति। सः तत्र पुराणादि शास्त्रेषु सम्यक् प्रतिपादितं कि सत्संगेन दैतेया यातुधाना मृगा खगा। केवलं सत्संगम अवलम्ब्य एव दैत्याः यातुधानाः मृगाः खगाः गन्धर्वाः अप्सरसा नागाः सिद्धाः चारणाः गुह्यकाः विद्याधराः एते सर्वे भगवन्तं प्राप्तवन्तः। मनुष्येषु वैश्याः शूद्राः स्त्रियः अन्त्यजाः रजस्तमः प्रकृतेषु विद्यमानाः हरिण्याः वृक्षाः वृन्दावने विद्यमानाः लतादयः वृक्षादयः ते सर्वेपि भगवन्तं प्राप्तवन्तः। अत्र कथयन्ति तत्र भागवते यत् कथितं कि बहवो मत्पदं प्राप्ता त्वाष्ट्रकायाधवादयः। सत्संगम अवलम्ब्य बहवः भगवत्पदं प्राप्ताः। के तर्हि त्वष्ट्रादयः कायाधवः। कायाधवः प्रह्लादः कयाधु पुत्रः। सः अपि जन्मकाले एव गर्भे एव भक्तप्रवरस्य नारदस्य संसंगं प्राप्य भगवतः एतादृशः महद्भक्तः संजातः। तो कथयन्ति कि बहवः मत्पदं प्राप्ता त्वाष्ट्रकायाधवादयः वृषपर्वा बलिर्बाणो मयश्चाथ विभीषणः सुग्रीवः हनुमान् ऋक्षो गजो गृध्रो बणिक्पथः व्याधः कुब्जा ब्रजे गोप्यो यज्ञपत्न्यस्तथा परे। एते सर्वे भक्ति मार्गम अवलम्ब्य भगवन्तं प्राप्तवन्तः। तत्र कायाधवः वृषपर्वा बलिः बाणः मयः विभीषणः सुग्रीवः हनुमान् ऋक्षराज गजः गृध्रः जटायु बणिक्पथः व्याधः कुब्जा गोप्यः ब्रजे विद्यमानाः गोप्यः तथा च यज्ञपत्न्यः। एताः यज्ञपत्न्यः काः? यदा भगवान् वृन्दावने विचरति तत्र ब्राह्मणाः यज्ञं कुर्वन्तः सन्ति। तेषाम् आसक्ति यज्ञकर्मणि आसीत्। यदा बुभुक्षिताः गोपाः भगवन्तं प्रार्थयन्ति तदा भगवान् तान् सर्वान् अत्र समीपे यज्ञशाला अस्ति, तत्र ब्राह्मणाः यज्ञं कुर्वन्तः सन्ति, भवन्तः तत्र गच्छन्तु, तदा तत्र गत्वा भोजनादिकं याचयन्तु। ते तत्र गच्छन्ति। एते गोपाः एते निम्न संस्कारादिहीनाः सन्तः, अतएव एतेषां कृते यदि वयं भोजनादिकं दद्मः, एतेभ्यः वार्तालापादिकं कुर्मः तर्हि मम यज्ञस्य हानिः भविष्यति इति विचार्य तदा ते ब्राह्मणाः तान् उपेक्षितवन्तः।
तत्र भोजनादिकम् अप्राप्य पुनः यदा ते गोपबालकाः भगवतः श्रीकृष्णस्य समीपे आगच्छन्ति तदा भगवान् श्रीकृष्णः कथयति, भवन्तः कुत्र गताः? भवन्तः पुनः तत्र यज्ञशालायां विद्यमाना या पत्नीशाला विद्यते तस्यां पत्नीशालायां गच्छन्तु। तदा ते तत्र गच्छन्ति और तत्रापि याचयन्ति कि भगवान् श्रीकृष्णः कियद्दूरे अस्ति, वयं सर्वे बुभुक्षिताः, किञ्चित् भोजनार्थं भोजनसामग्रीं प्रयच्छन्तु। तदा ताः सर्वाः भोजनसामग्रीं नीत्वा तत्र गच्छन्ति। पतयः निषेधयन्ति, परन्तु ताः निषेधिताः न भवन्ति। तत्र गत्वा एवं प्रकारेण स्वकीयां भगवद्भक्तिं प्रदर्शितवत्यः ताः यज्ञपत्न्यः, अतः ताः अपि भगवन्तं प्राप्तवत्यः। तर्हि तत्र भागवते कथितं, एते सर्वे तेनाधीत श्रुतिगणा नोपासित महत्तमाः। एतैः न श्रुतिगणाधीताः न महत्तमाः उपासिताः, अव्रत अतप्त तपसः। व्रतमपि नाचरितवन्तः एते सर्वे जेतां नामानि अत्र गृहीतानि। तपस्यासु एतेषामपि आसक्तिः न जाता, तथापि सत्सङ्गान् माम् उपागताः, केवलं सत्सङ्गेन माम् उपागताः सम्प्राप्ताः। केवलेन हि भावेन गोप्यो गावो नृगाः नगाः मृगाः। भगवान श्री कृष्ण कथयति, भाव मात्रेण गोप्यः गावः नगाः मृगाः माम अंजसा अनायासेन प्राप्तवन्तः। अत्र एवं प्रकारेण यद् एतस्य महत् संगस्य महती उपयोगिता भक्तौ या भक्ति मार्गे अस्ति तेषां विषये अत्र प्रतिपादनं कृतं। तर्हि एषा भक्ति अत्र भक्तौ के अधिकारिणः, कैः भक्ति कर्तव्या? भगवान् सुखदेवस्य डिन्निमः घोषः विद्यते श्रीमद्भागवते, यद् अकामः सर्वकामो वा मोक्षकामो उदारधि तीव्रेण भक्ति योगेन यजेत पुरुषं परम। अकामः सर्वकामो वा मोक्षकामो उदारधि तीव्रेण भक्ति योगेन यजेत पुरुषं परम। तर्हि अकामः स्यात्, कापि कामना नास्ति, मतलब अनासक्तः अस्ति, संसारे कामना नास्ति। अकामः सर्वकामो सर्वविधाः कामनाः सन्ति। अकामः सर्वकामो वा अथवा संसार सागरात् तर्तुम् इच्छति, मोक्षं वाञ्छति। अकामः सर्वकामो वा मोक्षकामो उदारधि। तर्हि कापि कामना न स्यात्, सर्वविध कामना स्यात्, मोक्ष कामना स्यात्, भवतु नाम सर्वाः कामना। तैः उदार बुद्ध्या तीव्रेण भक्ति योगेन यजेत पुरुषं परम पुरुषं यजेत। तेन सर्वविधाः कामनाः और अकामनाः सर्वाः सिद्धाः भविष्यति। तो भक्ति मार्गे सर्वविध कामना युक्तः, कामना रहितः, मोक्ष कामना युक्तः सर्वे अधिकारिणः सन्ति। अतएव कथितं भागवते तत्र आत्मारामोऽपि मुनयः निर्ग्रन्था अप्युरुक्रमे कुर्वन्त्यहेतु किं भक्तिम् इत्थं भूतगुणो हरिः। आत्मारामोऽपि मुनयः, आत्मारामाः मुनयः के? आत्मनिर्मन्ते इति आत्मारामाः सुखदेवादयः नारदादयः ते सर्वेपि आत्मारामोऽपि मुनयः निर्ग्रन्थाः। तेषां जन्मजन्मान्तरस्य कर्मवासनायाः कापि ग्रन्थि नास्ति, सर्वविधाः ग्रन्थिः उद्घाटिताः। तर्हि आत्मारामोऽपि मुनयः निर्ग्रन्थाः सन्तः अपि तेषां किमपि प्रयोजनं नास्ति भक्तौ, तथापि उरुक्रमे कुर्वन्ति अहेतु किं भक्तिं कुर्वन्ति, हेतुरहितां भक्तिं कुर्वन्ति इत्थं भूतगुणो हरि। वयं जानीमः
प्रायः एषा कथा प्रसिद्धा वर्तते यत् सुखदेवः यदा मातुः गर्भात् 12 वर्षं यावत् मातुः गर्भे आसीत् 12 वर्षानन्तरं यदा सः मातुः गर्भात् प्रकटितः तस्मिन् क्षणे एव पितरं व्यासदेवं प्रणम्य सः निवृत्तमार्गे सन्तः निवृत्तमार्गम् अवलम्ब्य तत्र गच्छति, हिमालये गच्छति। तदा पिता तम् आह्वयति, वदति कि यं प्रभ्रन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातरयाजुहाव। यदा सः अपेतकृत्यं प्रव्रजन्तं जं प्रव्रजन्त अपेतकृत्यं मतलब जस्य सुखदेवस्य इदानीं संस्कारादयः अपि न जाताः, यज्ञोपवीतम् अपि न जातम् अस्ति, सः यदा गच्छति तदा द्वैपायनो विरह कातरया जुहाव। द्वैपायनः आह्वयति, परन्तु निवृत्तमार्गे निरतः स मुनिः सुखदेवः तत्र गच्छति तपः तप्तुं हिमालय कन्दरायां। तदा यदा सः गच्छति तदनन्तरमेव यदा नारदस्य उपदेशात् भगवान् वेदव्यासः 17 पुराणानाम् अनन्तरं श्रीमद्भागवत महापुराणं रचितवान्। तदनन्तरं सः श्रीमद्भागवतं रचयित्वा स्वशिष्यान् अध्यापितवान् तस्य श्रीमद्भागवत महापुराणस्य श्लोकाः। तर्हि तानि श्लोकान् स्वशिष्यान् अध्याप्य सः तत्र यत्र सुखदेवः वसति तत्र प्रेषयति कि भवान् तत्र गत्वा एतेषां श्लोकानां गानं कुर्वन्तु। तदा ते यदा व्यासशिष्याः तत्र गत्वा गानं कुर्वन्ति तर्हि सः सुखदेवः तेन आकर्षितः भवति। यदा श्लोकं भगवत महिम भगवत माहात्म्य परिपूर्णतमं श्लोकोच्चारणं शृणोति तदा तस्य समाधौ अस्ति, तस्य समाधिभङ्गः भवति। समाधिभङ्गात् सः तेषां शिष्यानां समीपे व्यासशिष्यानां समीपे आगत्य तान् अनुरोधं करोति कि पुनः उच्चारयन्तु। तर्हि ते शिष्याः कीदृशान् श्लोकान् तत्र केषां श्लोकानां गानं कृतवन्तः? बर्हापीडं नटवरवपुः कर्णयो कर्णिकारं। भगवतः श्रीकृष्णस्य स्वरूपं यस्मिन् सम्यक् प्रतिपादितम् अस्ति। बर्हापीडं नटवरवपुः कर्णयो कर्णिकारं बिभ्रद्वासः कनककपिशं वैजयन्तीं च मालां रन्ध्रान् वेणोरधरसुधया पूरयन् गोपवृन्दैः बृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः। अनेन श्लोकेन आकृष्टः भवति। तदनन्तरं कथयन्ति अन्यत् किमपि श्लोकं श्रावयन्ति। किं श्रावयन्ति? अहो बकी जमस्तनकालकूटं जिघांसया पाययदप्यसाध्वी। बकी पूतना स्तनकालकूटं जिघांसया श्रीकृष्णं दत्तवती। तर्हि लेभे गतिं धातृचितां ततोऽन्यत् कं वा दयालुं शरणं व्रजेम, कं वा दयालुं शरणं व्रजेम। एतादृशः दयालुः कः कि यः मारलेक्षया समागता पूतना ताभ्यः तस्यै पूतनायै अपि धातृचितां गतिं यः दत्तवान् तादृशः दयालु कः अस्ति? एतैः सर्वैः श्लोकैः आकृष्टः भागवत श्लोकैः आकृष्टः सन् सः निवृत्तनिरतः मुनिः सुखदेवः पुनः व्यासाश्रमे आगत्य पितुः समीपे उपविश्य भागवतस्य अध्ययनं करोति। एतादृशं भागवत महापुराणं वर्तते। अत्र बहुविधा भक्ति प्रतिपादिता विद्यते। तत्र समेषाम् अधिकारः अस्ति। इदानीं भक्तेः भेदाः के इति तथ्यं प्रतिपादयितुम् इच्छामि। तत्र प्रायः भक्ति द्विविधा।
शास्त्रेषु भक्ति द्विविधा प्रतिपादिता। वेदेषु जे यद उपासना कांडम वर्तते तस्मात् प्रारभ्य भक्ति शास्त्रम पुराणादिषु रामायणादिषु प्रायः व्यास रूपम भक्ति भक्ति प्राप्ता पुष्पिता पल्लविता च पुराणादिषु रामायणादिषु भवतु तत्र तत्र सूत्र ग्रंथे उपासना कांडानन्तरं ये सूत्र ग्रंथाः सन्ति तेषु सूत्र ग्रंथेषु अपि ग्रंथद्वयं प्राचीनतया प्राचीन ग्रंथ रूपेण विद्यमानाः ग्रंथद्वयं विद्यमानं वर्तते। प्रथमं भवति नारद भक्ति सूत्रम। तत्र नारदः मुनिः प्रायः 84 सूत्राणि रचितवान्। तदनन्तरं द्वितीयं यत् ग्रन्थम् अस्माभिः अवलोक्यते प्राप्यते तद्भवति शाण्डिल्य भक्ति सूत्रम्। अस्मिन् भक्ति सूत्र ग्रन्थे प्रायः 400 सूत्राणि सन्ति। तर्हि तत्र भक्तेः परिभाषा का? तत्र सा परानुरक्तिरीश्वरे इति शाण्डिल्यः मुनिः कथयति। ईश्वरे अनुरक्तिः सा परा। ईश्वरे जायमाना अनुरक्ति ईश्वरे जायमाना उपासना सा परा कथ्यते। नारद मुनि सा परम प्रेम रूपा सा त्वस्मिन् परम प्रेम रूपा इति कथयति कि त्वस्मिन् प्रेम रूपा सा भक्ति। तर्हि एषा भक्ति द्विविधा। प्रथमा का भक्ति तत्र अहं वदामि यत्र गौड़ी परा च। गौड़ी भक्ति परा भक्ति। गौड़ी भक्ति एव पुनः द्विविधा भवति। वैधि रागात्मिका च। तो एवं प्रकारेण यदि भक्तेः वर्गीकरणं कुर्मः तर्हि वैधि रागात्मिका परा च। वस्तुतः साध्यावस्थायाम् एषा एव साध्यावस्थायां या भक्ति सा गौड़ी भक्ति, सिद्धावस्थायां या भक्ति सा परा भक्ति। तर्हि साध्यावस्थायां या भक्ति वर्तते साध्यावस्थायां सा भक्ति वैधि रागात्मिका च। तब वैधि भक्ति नवधा भवति। रागात्मिका भक्ति हास्यादि रसभेदेन चतुर्दशधा। और ऐसा वैधि रागात्मिका एवं साध्या भक्ति कथ्यते। साधनावस्थायां विद्यमाना भक्ति कथ्यते। परा भक्ति तो साध्या भक्ति अस्ति। तर्हि नवधा भक्ति विषये शास्त्रेषु पुराणादि शास्त्रेषु बहु प्रतिपादितं बहु कथितम्। वस्तुतः नवधा भक्तिम अवलंब्य एव कोपि भक्ति मार्गे प्रचलन भगवन्तं प्राप्नोति प्राप्तुं शक्नोति। बहवः प्राप्तवन्तश्च। तर्हि एषा नवधा भक्ति का? अत्र नवधा भक्ति विषये श्रीमद्भागवते प्रह्लादः असुर बालकान् प्रति कथयति। श्रवणं कीर्तनं विष्णो स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इति पुंसार्पिता विष्णो भक्तिश्चेन्नवलक्षणा। कि भगवतः श्रवणं भगवतः कीर्तनं श्रवणं कीर्तनं विष्णो स्मरणं भगवतः स्मरणं भगवतः सदैव स्मरण भगवतः सदैव स्मरणं कर्तव्यं। तो अर्चन श्रवणं वन्दनं दास श्रवणं कीर्तनं विष्णो स्मरणं पादसेवनं भगवतः चरण सेवा चरणारविन्दस्य सेवा अर्चनं भगवतः अर्चनं पूजादिकं
वंदनम भगवतः वंदनम, प्रमाणांजलि निवेदनम, प्रणाम करणम, अर्चनम वंदनम दास्यम, भगवती सख्य दास्य भाव करणम, भगवती दास्य भाव करणम, दास्यम सख्यम, भगवते भगवती सख्य भाव करणम, सख्यम यथा अर्जुन, दास्य भाव करणम यथा हनुमान, अंजलम वंदनम दास्यम सख्यम आत्मनिवेदनम, आत्मनिवेदनम दास्यम सख्यम आत्मनिवेदनम इति नवलक्षणा विश्लो प्रयुज्यमाना नवलक्षणा भक्ति भवति। तर्हि अत्र या नवलक्षणात्मिका भक्ति अस्ति, तर्हि एकैकया भक्त्या किं सर्वासां भक्तीनां करणेन, वैदिक भक्तीनां नवधा भक्तीनां करणेन एव कल्याणम् उत वा एकैकया, तो कथयन्ति कि एकैकया भक्त्या एव कस्यापि कल्याणं भवितुमर्हति। तर्हि कया भक्त्या कस्य कल्याणं जातम्, अस्मिन् विषये एकः परम्परागत प्राप्तः श्लोकः अस्माभिः कथ्यते कि श्री विष्णो श्रवणे परीक्षिदभूत् वैयासकिः कीर्तने, विष्णोः श्रवण भक्तिं कृत्वा परीक्षित मुक्तः अभवत्। श्री विष्णो श्रवणे परीक्षिदभूत् वैयासकिः कीर्तने, प्रहलाद स्मरणे, वैयासकिः कीर्तने, वैयासकी सुखदेवः, सुखदेवः कीर्तन भक्त्या भगवन्तं प्राप्तवान्। वैयासकिः कीर्तने प्रहलाद स्मरणे, स्मरण भक्तिं कः कृतवान्, तर्हि प्रहलादः, प्रहलाद स्मरणे तदङ्घ्रि भजने लक्ष्मी पृथुः पूजने, तदङ्घ्रि भजने लक्ष्मी, विष्णु चरण सेवायां वर्तमाना भवति लक्ष्मी, तो तदङ्घ्रि भजने लक्ष्मी, पृथुः पूजने और भगवती पूजन भक्तिं कः कृतवान्, पूजन भक्तिम् अवलम्ब्य कः मुक्तः अभवत्, तर्हि पृथु, तदङ्घ्रि भजने लक्ष्मी पृथु पूजने, अक्रूरस्त्वभिवादने कपिपति दासे च सख्येऽर्जुन, अक्रूरः भगवन्तं प्रणमति स्म प्रतिक्षणं, तर्हि अक्रूरस्त्वभिवादने कपिपतिः दास्ये, दास्य भक्ति कस्य प्रसिद्धा, तर्हि कपिपतेः हनुमतः, तो कपिपति दास्ये च सख्येऽर्जुन, सख्य भक्ति कस्य प्रसिद्धा, अर्जुनस्य, तो सख्येऽर्जुनः सर्वस्वात्म निवेदने बलिरभूत्, कृष्णाप्ति येषां परम, सर्वस्वात्म निवेदने बलि अभूत, तो सर्वस्वात्म निवेदनं कृत्वा आत्मानम् अपि समर्प्य, स्वकीयं राज्यं लोकादिकं सर्वं समर्प्य, तर्हि आत्मानम् अपि समर्प्य बलिः भगवन्तं प्राप्तवान्, तर्हि कृष्णाप्ति येषां परम, एवं प्रकारेण नवधा भक्ति माध्यमेन एते सर्वे भगवन्तं प्राप्तवन्तः। तर्हि सर्वत्र भगवत भक्ति विषये बहुविधा चर्चा अस्माभिः प्राप्यते। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा, न तपस्यया न वेदाभ्यासेन वेदाध्ययनेन न ज्ञानेन, न ज्ञानेन मतलब ज्ञान योगः निरस्तः, अत्र कर्म योगोपि निरस्तः, न कर्मणा, न तपोभिः न वेदैः न ज्ञानेन न कर्मणा, हरिर्हि साध्यते भक्त्या, हरि तु भक्त्या साध्यते प्रमाण, हरिर्हि साध्यते भक्त्या प्रमाणं, तत्र गोपिकाः प्रमाणं सन्ति कि भक्त्या एव हरि साध्यते। तो व्याध अस्मिन् विषये कथयन्ति जनाः कि तत्र भगवन्तं नृसिंहम् अस्तुवन् प्रहलादः, भक्तप्रवरः प्रहलादः, के अधिकारिणः, केषाम् अधिकारः, भक्तौ भक्ति मार्गे केषाम् आवश्यकता, कथम भक्ति मार्गस्य भक्ति मार्गे
आरोहणं कर्तुं किं किम् आवश्यकम् इत्यस्मिन् विषये नृसिंहम् अस्तुवन् भक्तराजः भक्तप्रवरः भक्तश्रेष्ठः प्रह्लादः कथयति मन्ये धनाभिजनरूप तपः श्रुतौज। स कथयति तेजः प्रभाव बल पौरुष बुद्धि योगा मन्ये धनाभिजनरूप तपः श्रुतौज। सः प्रह्लादः कथयति कि धनाभिजन, धन मतलब बहुधनम स्यात्, धनी भवेत् सः भक्त। अभिजनम मतलब उच्च कुले जन्म भवतु। तो धनाभिजन रूप सुंदरम रूपम स्यात्, रूप तपः तपस्यादिकम स्यात्, श्रुत माने वेद ज्ञानम स्यात्, श्रुतौज ओजम स्यात्। मन्ये धनाभिजन रूप तपः श्रुतौज तेजः स्यात्, तेजः प्रभावम स्यात्, बलम स्यात्, पौरुषम स्यात्। धनाभिजन रूप तपः श्रुतौज मन्ये धनाभिजन रूप तपः श्रुतौज तेजः प्रभाव बल पौरुष बुद्धि योगा बुद्धि इत्यादिकम स्यात्। तर्हि सः सर्वान् एतान् सर्वान् निषेधयति भक्तराज प्रह्लादः कि न धनस्य आवश्यकता अस्ति, न उच्चकुले जन्मनः आवश्यकता अस्ति, न विद्या बुद्धेः आवश्यकता अस्ति। मन्ये धनाभिजन रूप तपः श्रुतौज तेजः प्रभाव बल पौरुष बुद्धि योगा। सः कथयति डिंडिम घोष रूपेण सः कथयति कि नाराधनाय हि भवन्ति परस्य पुंसः, परस्य भगवतः पुंसः परस्य पुरुषस्य आराधनाय एतत् सर्वं न भवति। नाराधनाय हि भवन्ति परस्य पुंस। उदाहरणं किं ददाति भक्त्या तुतो स भगवान् गजयूथपाय, भगवान् गजयूथपाय गजेन्द्रस्य उपरि भक्त्या तुतो स तस्य आवाहनेन वैकुंठलोकात् गरुडं विहाय भगवान् तस्मिन् सरोवरे संप्राप्तः। और तथा च तत्र विद्यमानं ग्राह सहितं गजेन्द्रं बहिः सरोवरात् बहिः निष्कास्य चक्रेण सुदर्शन चक्रेण तस्य वधं विधाय तस्य भक्त श्रेष्ठस्य गजेन्द्रस्य रक्षाम् अकरोत्। तर्हि तत्र एतेषां समेषां बृहत्तमानां योगानां धनादीनां योगानां आवश्यकता नास्ति। अन्ये कथयन्ति व्याधस्याचरणं ध्रुवस्य च वयः विद्या गजेन्द्रस्य का। कथयन्ति कि व्याधस्य आचरणं कीदृशं, ध्रुवस्य वयः अवस्था का आसीत्, 5 वर्षीया अवस्था तस्य। गजेन्द्रस्य विद्या का आसीत्, का जातिर्विदुरस्य, विदुरस्य जाति का आसीत्। यादवपते उग्रस्य, यादवपति यदुपति उग्रसेनस्य किं पौरुषम् आसीत्, किं पुरुषार्थम् आसीत्। कुब्जायाः किं कमनीयं रूपम् आसीत्, किं सुदामा धनी आसीत्, किं तत्सुदाम्नो धनम्। तर्हि व्याधस्याचरणं ध्रुवस्य च वयः विद्या गजेन्द्रस्य का जातिर्विदुरस्य यादवपते रुग्रस्य किं पौरुषम्। कुब्जाया कमनीय रूपमधिकः किं तत्सुदाम्नो धनम्। भक्त्या तुष्यति केवलं न च गुणैर् भक्तिप्रियो माधवः, भक्तिप्रियो माधवः। तर्हि निश्चितमेव तर्हि अनुरागपूर्वकं यदि कोऽपि भक्तिमार्गे आरूढं भवति सः मुक्तः भवति। किम् अनुरागेण विना द्वेषात् कामात् भयात् अस्नेहात् यदि कोऽपि जलं किञ्चित् यदि कोऽपि भक्तिं करोति तस्य का गतिः भवति। कथयन्ति कि तस्य अपि तादृशः एव भगवत्, सः अपि भगवन्तं प्राप्नोति। कथं भागवते कथितं कामात् द्वेषात् भयात् स्नेहात् यथा भक्तेश्वरे मनः। भक्तेश्वरे भक्त्या ईश्वरे यथा मनः गच्छेत्। भवतु नाम स्नेहात् गच्छेत्, भवत् नाम कामात् गच्छेत्, भवत् नाम द्वेषात्, भवत् नाम द्वेषात् गच्छेत्, भयात् वा गच्छेत्।
जेन केनापि माध्यमेन कुछ पूछ के जेन केनापि माध्यमेन भगवती यदि मनः गच्छति तर्हि ते सर्वे विमुक्ताः भवन्ति। आवेश्य तदघं हित्वा केचन कामात्, केचन द्वेषात्, केचन भयात्, केचन स्नेहात् भगवती श्रीकृष्णे मनम् आवेश्य पापं त्यक्त्वा तद्गतिं सम्प्राप्ताः। के तर्हि गोप्यः कामात्, गोप्यः कामात्, गोप्यः तु कामात्, काम भावनया भगवन्तं प्राप्नुयुः। भयात् कंसः, भय कारणात् कंसः भगवन्तं, और द्वेषात् चैद्यादयो नृपा, द्वेष कारणात् चैद्यादयः दन्तवक्त्रादयः भगवन्तं प्राप्तवन्तः। और संबंधात्, संबंधिनः आसन् विष्णयः, वृष्णिवंशीयाः संबंधिनः आसन्, यदुवंशीयाः संबंधिनः आसन्। तो संबंधात् वृष्णयः, नारदस्य वचनमस्ति युधिष्ठिरं प्रति भागवते, तर्हि संबंधात् वृष्णयः स्नेहाद् यूयम्। नारदः कथयति कि यूयं स्नेहाद् यूयम्, अस्नेहवशात् भवन्तं युधिष्ठिरादयः भक्त्या वयं विभो, और भक्त्या भगवत भक्त्या वयं नारदादयः भगवन्तं प्राप्तवन्तः। एवमेव प्रकारेण एषा भक्ति सर्वेषां कृते कल्याणकारिणी, सर्वेषां कृते मोक्षदायिनी, भवति। अत्र यदि कोऽपि दुराचारी भूत्वा अपि भगवन्तं भगवद्भक्तिं करोति, यथा अजामिल, तर्हि तस्य का गति भवति? तो अजामिलस्य गति वयं जानीमः कि नारायणं स्वकीयं पुत्रं नारायणम् आहूतवान्, तस्य मुखेन म्रियमाण समये, मरण समये नारायण नामोच्चारितः स मुक्तो जातः। तर्हि भगवान् अपि श्रीमद्भगवद्गीतायां स्वयं कथयति, अपि चेत् सुदुराचारो, बहुत अत्याचारी है, भजते माम अनन्यभाक्। सुदुराचारोऽपि मनुष्यः अनन्यभाक्, न अन्यः अनन्यः सन्, यस्य अन्यः नास्ति, यस्य मनसि अन्यः नास्ति, तादृशः अनन्यः भूत्वा यदि कोऽपि दुराचारी कोऽपि दुराचारी अपि भगवन्तं स्मरति, तो भगवान् किं कथयति तस्मिन् विषये? तस्य विषये साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः। साधु, स साधु एव मंतव्यः, यतो हि सम्यक् व्यवसितः, तस्य निश्चयः सम्यक्, तेन सम्यक् निश्चयं कृतं, तेन निश्चयेन स किं भवति? क्षिप्रं भवति धर्मात्मा, क्षिप्रं भवति धर्मात्मा सत्स्वच्छान्तिं निगच्छति। सः सुदुराचारीपि क्षिप्रं धर्मात्मा भवति और सत्स्वत् आत्यंतिकां शांतिं प्राप्नुयाति, गच्छति। कौन्तेय प्रतिजानीहि, भगवान् प्रतिवचनं ददाति, हे कौन्तेय प्रतिजानीहि वचनं ददामि, न मे भक्तः प्रणश्यति। भवत् सुदुराचारी अपि भक्तः सः कदापि न प्रणश्यति, नष्टः न भवति। एवं प्रकारेण एषः भक्तिमार्गः समेषां कृते सहजः, सुगमः, सरलश्च मार्गः वर्तते। अत्र सर्वे अधिकारिणः यत्किञ्चित् गुरूणाम् आशीर्वादेन अस्माभिः यत्र किञ्चित् व्याख्यानं मया दत्तं, तस्मिन् व्याख्याने याः त्रुटयः ते संस्कृतानुगारिणः विद्वांसः संशोध्य मां स्वीकरिष्यन्ति इति वारं पौनः पुण्येन तेषु सर्वेषु संस्कृतानुरागिषु स्वकीयां प्रणिताञ्जलिं विनिवेद्य
अत्र अवकाशं प्रकल्पितवद्भ्यः संस्कृति संस्कृत संस्कार समितेः ये सदस्याः तेभ्यः सर्वेभ्यः प्रणमांजलिं विनिवेदयामि। कृत आत्मकृतज्ञतां प्रकट्य अत्रैव स्वकीयां वाणीं विरमामि। नमस्काराः सर्वेभ्यः। जय जगन्नाथ।